येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। पूर्वं वयं गृधदृह ईर्ष्यासूयार्थानां यं प्रति कोपः इति सूत्रस्य व्याख्यां बालमनोरमाधारेण अधीतवन्तः। तत्र केचन प्रसिद्धाः प्रयोगाः अपि दृष्टाः। कस्मैचित् कुप्यति इति प्रयोगः असाधुः इत्यपि व्याख्यायाम् अस्माभिरधीतम्। तेनैव सम्बद्धमिदं सूत्रं, परन्तु सम्प्रदानसंज्ञाविधायकं सूत्रं नास्ति। इदं कर्मसंज्ञाविधायकं सूत्रम् आरभते, सम्बन्धः तत्रैव अस्ति। कृतदृहोरुपसृष्टयोः कर्म इति सूत्रम्। किं सूत्रं? कृतदृहोः उपसृष्टयोः कर्म। अस्मिन् त्रीणि पदानि वर्तन्ते। कृतदृहोः इत्येकं पदम्, उपसृष्टयोः इति द्वितीयं, कर्म इति तृतीयं पदम्। प्रसङ्गस्तु सम्प्रदानसंज्ञायाः विषयः, परन्तु अत्र कर्मसंज्ञा विधीयते। सम्प्रदानसंज्ञा प्राप्ता चेत् कर्मसंज्ञा इति वदन्ति। कुतः सम्प्रदानसंज्ञा प्राप्ता? पूर्वस्मिन् सूत्रे कृधदृह अनयोः प्रयोगे यं प्रति कोपः तस्य कर्मसंज्ञा, तस्य सम्प्रदानसंज्ञा इति पठितम्। तेन आधारेण अत्रापि सम्प्रदानसंज्ञा प्राप्ता चेत् कर्मसंज्ञा विधीयते इति प्रसङ्गः तत्रैव आगतः, कृधदृहविषयकः। अतः एतेषु सूत्रेषु, सम्प्रदानसंज्ञाविधायकेषु सूत्रेषु मध्ये पाणिनिः इदं सूत्रं पठति। यद्यपि इदं कर्मसंज्ञाविधायकं सूत्रं, तथापि पूर्वं सम्प्रदानसंज्ञाविषये ये धातवः उक्ताः तैः धातुभिः सम्बद्धम् इति कृत्वा तेषु सम्प्रदानसंज्ञाविधायकेष्वेव इदम् आयाति। पूर्वं कर्मसंज्ञायाः भेदेषु ईप्सितकर्म, अनीप्सितकर्म, एवम् अकथितकर्म, अन्यसंज्ञाप्राप्ति, अर्थात् अन्या काचित् संज्ञा वस्तुतः प्राप्नोति परन्तु कर्मसंज्ञा विधीयते इति चतुर्थः कश्चन विभागः पठितः। तस्मिन् विभागे अधिशींस्थासां कर्म, अभिनिविशश्च, उपान्वध्याङ्वसः, एवं दिवः कर्म च, तथा एतानि सर्वाण्यपि सूत्राणि आगतानि। तथैव इदमपि सूत्रं तत्र आयाति, कृधदृहोरुपसृष्टयोः कर्म। किमर्थं? वस्तुतः सम्प्रदानसंज्ञा प्राप्ता परन्तु कर्मसंज्ञा विधीयते इति अत्र इदमपि कर्म अन्यां संज्ञां, अन्यस्याः संज्ञायाः अपवादभूता वर्तते। किं वदति? सोपसर्गयोः अनयोः योगे यं प्रति कोपः तत्कारकं कर्मसंज्ञं स्यात्। सोपसर्गयोः अनयोः योगे, सोपसर्गयोः नाम उपसृष्ट इति शब्दस्य अर्थः अयम्। सोपसर्गयोः, उपसर्गसहितयोः, अनयोः, कृधदृहोः योगे यं प्रति कोपः, यस्मिन् कोपः अस्ति तत्कारकं कर्मसंज्ञं स्यात्। तस्य कारकमिति संज्ञा तु भवति, तस्य कारकस्य कर्मसंज्ञा अपि भवति इति वदति। उदाहरणं, क्रूरम् अभिक्रुध्यति, क्रूरम् अभिदृह्यति। अत्र उपसर्गः सोपसर्गः इति वदति, सः उपसर्गः कः भवेत् इति न निर्दिशति। यः कोऽपि वा उपसर्गः, अत्र अभिक्रुध्यति इति उदाहरणम्, अभिदृह्यति इति उदाहरणं। यं प्रति कोपः, क्रूरं प्रति कोपः, क्रूरे कोपः, अतः क्रूरस्य अनेन सूत्रेण कर्मसंज्ञा, कर्मसंज्ञायां सत्यां
द्वितीया विभक्तिः। अतः क्रूरम् अभिक्रुध्यति क्रूरम् अभिद्रुह्यति इति निष्पन्नम्। अधुना तस्य बालमनोरमा व्याख्यां पठामः। उपसृष्टयोः इत्येतद् व्याचष्टे सोपसर्गयोः इति। उपसृष्टयोः अर्थात् उपसर्गसहितयोः इति। पूर्वसूत्रापवादोऽयं। पूर्वसूत्रं नाम किं? कृधदृह ईर्षा सूयार्थानां यं प्रतिकोपः इति सूत्रं। तस्य अपवादभूतसूत्रमिदं कृधदृहोरुपसृष्टयोः कर्म। हरेः क्रोधोद्देश्यत्वाभावात् क्रियया यमभिप्रैति इति सम्प्रदानत्वस्य न प्रसक्तिः। नापि तादर्थ्यचतुर्थ्याः कृधद्रुहोः अकर्मकत्वान्न हरेः कर्मत्वम्। अतः शेषषष्ट्यां प्राप्तायां वाचनिकं कर्मत्वम्। इदं पूर्वेणापि सम्बध्नाति। हरेः क्रोधद्रोहोद्देश्यत्वाभावादिति हरये क्रुध्यति इत्यत्र सम्बद्धः। अत्र तु क्रूरम् अभिक्रुध्यति इति खलु। इदम् अन्यत्रापि तथैव अस्ति वा? हरेः इत्येव दत्तवती। अतः क्रियया यमभिप्रैति ससम्प्रदानमिति वार्तिकेन वा अथवा तादर्थ्ये चतुर्थी इति वार्तिकेन वा अत्र चतुर्थी न सिद्ध्यति। कुतः? हरेः क्रिया उद्देश्यत्वाभावात्। हरौ क्रोधः अस्ति। हरये क्रुध्यति नाम क्रोधे उद्देश्यः हरिः नास्ति, द्रोहे उद्देश्यः हरिः नास्ति इति कृत्वा तत्र क्रियया यमभिप्रैति ससम्प्रदानम् इत्यस्य वा तादर्थ्ये चतुर्थी वाच्य हर्यर्थं क्रोधः हर्यर्थं द्रोहः हरये क्रुध्यति। यथा कुण्डलाय हिरण्यं रन्धनाय स्थाली इत्यादिषु उदाहरणेषु स्थाली किमर्थं रन्धनाय, सुवर्णं किमर्थं कुण्डलाय इति एवं तादर्थ्ये तत्र चतुर्थी सिद्धा। तादृशी चतुर्थी अपि अत्र न सिद्ध्यति तादर्थ्याभावात्। अतः अत्र चतुर्थी साधनाय सम्प्रदानसंज्ञा विधीयते। कृधदृह ईर्षासूयार्थानां यं प्रतिकोपः इति सम्प्रदानसंज्ञा। अत्र तु कर्मसंज्ञा विधीयते कृधदृहोरुपसृष्टयोः कर्म इति। अनयोः कृधदृहोरुभयोः अपि अकर्मकत्वात् नाम एता उभावपि अकर्मकौ स्तः इति पूर्वमपि पठितम्। अकर्मकौ स्तः, अतः कर्तुरीप्सिततमं कर्म इति सूत्रेणापि कर्मसंज्ञा न सिद्ध्यति। अतः कर्मसंज्ञायाः सिद्धिर्नास्ति। एवं अन्येषु प्रसङ्गेषु तु सम्प्रदानस्य चतुर्थ्याः वा सिद्धिर्नास्ति इति कृत्वा अत्र शेषषष्ट्यां प्राप्तायां वाचनिकं कर्मत्वम् इति बालमनोरमाकारः प्रतिपादयति। शेषषष्ट्यां प्राप्तायां वाचनिकं कर्मत्वम्। अत्र शेषषष्ठी प्राप्ता वाचनिकं कर्मत्वं नाम कर्मसंज्ञा अनेन सूत्रेण विधीयते इति वदति। अत्र शेखरे पूर्वसूत्रापवादोऽयम् इति वदति। लघुशब्देन्दुशेखरे वदति उपसृष्टयोः इत्यस्य अर्थमाह सोपसर्गयोः। वैयाकरणनिकाये एषः एतदर्थकत्वेन प्रसिद्धः। निकायः नाम शास्त्रं, निकाये नाम शास्त्रे, वैयाकरणनिकाये नाम व्याकरणशास्त्रे उपसृष्ट इति शब्दस्य अर्थः उपसर्गसहितः इत्येव प्रसिद्धः। पूर्वसूत्रापवादोऽयम् इति वदति। पूर्वसूत्रापवादः नाम कृधदृह ईर्षासूयार्थानां यं प्रतिकोपः इति सूत्रेण प्राप्तायाः सम्प्रदानसंज्ञायाः अपवादः अयम् इति वदति। यदीयः इति एतावदेव अस्ति अत्र लघुशब्देन्दुशेखरे।
अत्र तु वयं बालमनोरमायां पश्यामश्चेत् शेषषष्ट्यां प्राप्तायां वाचनिकं कर्मत्वम् इति वदति। मूले तु पठितवन्तः, मूले अस्ति वा? मूले तु नास्ति, क्रूरम् अभिक्रुध्यति। अत्रैव बालमनोरमायां दत्तं पूर्वसूत्रापवादोऽयम् इति। पूर्वसूत्रापवादः नाम कृतद्रुह ईर्ष्यासूयार्थानां यं प्रतिकोपः इत्यस्य अपवादः। अर्थात् सम्प्रदानसंज्ञा प्राप्ता चेत् तां बाधित्वा अत्र का संज्ञा विधीयते? कर्मसंज्ञा विधीयते। अवगतं वा? आम्, अत्र वाचनिकं कर्मत्वम् इति वदति खलु, ततः पूर्वमेव अकर्मकत्वात् न हरेः कर्मत्वम् इति। सत्यम्, अतः एव कर्मत्वं न सिद्धं, तेन वचनेन वदति। सिद्धं चेत् वचनेन कथनस्य अपेक्षा नास्ति खलु। सकर्मकत्वं चेत् अन्येन सिद्ध्यति। अवगतं वा? यथा अकर्मकधातुभिर्योगे देशः कालः भावः गन्तव्योद्वा च, तत्र वार्तिकमेकं पठितम्। अकर्मकधातवः सन्ति चेदपि केषाञ्चन कर्मसंज्ञा सिद्ध्यति, कालवाचकानां भाववाचकानाम् इति वदति। वस्तुतः तत्र कर्मसंज्ञा न सिद्धा, अतः वार्तिकेन आरभते इति केचन वदन्ति। पुनः तत्रापि कर्मसंज्ञायाः सिद्धिप्रकारं बोधयन्ति। परन्तु किमर्थम् एतत् सर्वम्? अकर्मकाः सन्ति चेत् कर्मसंज्ञा भवितुमर्हति वा? तदेव नास्ति। अतः सूत्रस्य आरम्भः क्रियते। अतः वचनेन विदधाति कर्मसंज्ञाम् इति। अत्र वचनम् इत्युक्ते सूत्रमेव। वाचनिकं कर्मत्वं नाम वचनेन अत्र कर्मसंज्ञां करोति। अस्तु, धन्यवादः। अनन्तरम् इत्युक्ते अत्र हरिः कोपस्य किं क्रोधस्य उद्देश्यं नास्ति इति। उद्देश्यं नास्ति। यं प्रति कोपः इति खलु वदति। यस्मिन् कोपः वर्तते तस्य अत्र कर्मसंज्ञा। अनन्तरं राधीक्ष्योर्यस्य विप्रश्नः, राधीक्ष्योः यस्य विप्रश्नः इति विभागः। अनेनापि सूत्रेण कर्मसंज्ञा विधीयते। कदा? राधीक्ष्योः, राधधातुप्रयोगे ईक्षधातुप्रयोगे च। विप्रश्नः कस्य सम्प्रदानसंज्ञा? विप्रश्नः। विप्रश्नः नाम यदीयः विविधः प्रश्नः। विप्रश्नः नाम कः अर्थः? विविधः प्रश्नः। यदीयः विविधः प्रश्नः क्रियते तस्य सम्प्रदानसंज्ञा। यदीयः नाम यस्य विषयक प्रश्नाः अत्र भवन्ति तस्य सम्प्रदानसंज्ञा भवति। यदीयः विविधः प्रश्नः क्रियते तस्य सम्प्रदानसंज्ञा। कृष्णाय राध्यति, कृष्णाय ईक्षते वा। पृष्टः गार्गः शुभाशुभं पर्यालोचयति। कृष्णविषयकः प्रश्नः क्रियते तदा गर्गः नाम तेषां गुरुः गर्गः शुभाशुभं पर्यालोचयति। शुभाशुभं पर्यालोचयति नाम कृष्णस्य शुभ अशुभ पर्यालोचनं करोति गर्गः। कदा? कृष्णविषयकप्रश्नः क्रियते। केन क्रियते इति चेत् यशोदा अथवा नन्दः ताभ्यां प्रश्नः कृतः कृष्णस्य भविष्यत् कथं भवति इति। तदा शुभाशुभं पर्यालोचयति गर्गः। यस्य विषयकः विविधः प्रश्नः तस्य अधुना सम्प्रदानसंज्ञा भवति राधधातुप्रयोगे ईक्षधातुप्रयोगे च इति वदति। राधीक्ष्योः यदीयः इति यद्विषयकः इत्यर्थः। विप्रश्नः इत्येतदेव व्याचष्टे विविधः प्रश्नः। विप्रश्नः नाम विविधः प्रश्नः। कृष्णाय राध्यति, कृष्णाय ईक्षते वा। पृष्टः गार्गः इति। गर्गो नाम ज्योतिषशास्त्रवित् ऋषिविशेषः।
गर्गः नाम कश्चन ऋषिः सः ज्योतिषशास्त्रवित् सः कृष्णाय राध्यति कृष्णाय ईक्षते कः गर्गः कृष्णाय राध्यति गर्गः कृष्णाय ईक्षते इति वस्तुतः राधधातोः अर्थः कः संसिद्धिः ईक्षधातोः अर्थः कः दर्शनं राधसंसिद्धौ ईक्षदर्शने इति इह तु प्रश्नविषयशुभाशुभपर्यालोचनमर्थः यस्य विप्रश्नः इति लिङ्गात् प्रश्नविषय शुभाशुभपर्यालोचनम् अत्र राधधातोः ईक्षधातोश्च यद्यपि अर्थः एवं वर्तते संसिद्धिः दर्शनमिति तथापि विप्रश्नः इति शब्दस्य प्रयोगात् विविधः प्रश्नः इति अर्थः तत्र विवक्षितः अतः राधधातोः ईक्षधातोश्च कथमर्थः भासते प्रश्नविषयशुभाशुभपर्यालोचनम् विप्रश्नः नाम विविधः प्रश्नः विविधः प्रश्नः क्रियते चेत् किं तत्र कर्म भवति शुभाशुभ अयं पृच्छति कृष्णस्य अग्रिमे मासे कथं भवति जीवनं कथमस्ति अग्रिमं जीवनम् इति नन्दः पृच्छति तदा गर्गः कृष्णाय राध्यति गर्गः कृष्णाय ईक्षते गर्गः कृष्णविषयकं दर्शनं करोति कीदृशम् अस्य शुभाशुभपर्यालोचनं करोति कथं शुभं वर्तते अशुभं वर्तते इति पर्यालोचयति एषः अर्थः आयाति कृष्णाय ईक्षते इत्यस्य तथैव कृष्णाय राध्यति इति वाक्यस्यापि सः एव अर्थः कथम् अयम् अर्थः आगतः विप्रश्न इति शब्दबलेन सूत्रे विप्रश्न इति उक्तत्वात् विविधः प्रश्नः इत्यर्थः सिद्ध्यति स च विविधः प्रश्नः कथम् अत्र स्वीक्रियते शुभाशुभपर्यालोचनम् अर्थत्वेन स्वीक्रियते प्रश्ने कृते सति पर्यालोचयति इत्यर्थे अनयोः प्रयोगे यस्य विषये प्रश्नः तस्य सम्प्रदानसंज्ञा शुभाशुभं पर्यालोचयति इत्यर्थः अत्र शुभाशुभस्य च प्रश्नविषयस्य च धात्वर्थेन उपसंग्रहात् अकर्मकौ एतौ राध इति धातुर्वा ईक्ष इति धातुर्वा अकर्मकौ स्तः कथमेतौ अकर्मकौ इति चेत् शुभाशुभं पर्यालोचयति इत्यर्थः राधधातोः ईक्षधातोश्च इति पूर्वमेव खलु पठितं शुभाशुभं पर्यालोचयति इत्यर्थः राधधातोरेव अस्ति इति कृत्वा यथा शब्दायते शब्दं करोति शब्दधातोः एव फलं यद्वर्तते नाम तद् धातोः अर्थत्वेनैव सङ्गृहीतं कर्मणः फलं नाम तथा न कर्मणः शब्दं करोति इत्यर्थे एव शब्दायति इति प्रयोगः तस्य धातोः शब्दाय इति धातोः कर्म यद्वर्तते शब्दम् इति तद् धात्वर्थेनैव सङ्गृहीतमिति कृत्वा शब्दाय इति क्यङन्तस्य अकर्मकत्वम् इति यथा पूर्वं पठितं गतिबुद्धिसूत्रे तथा अत्रापि राधधातोः ईक्षधातोश्च शुभाशुभं पर्यालोचयति इत्यर्थः इति कृत्वा तत्र शुभाशुभम् इति कर्म धातोः अर्थेनैव उपसंगृहीतमिति कृत्वा तस्य अकर्मकत्वं कस्य राधधातोः ईक्षधातोश्च अतः अकर्मकत्वादेव राधधातोः श्यन् इति विकरणप्रत्ययः क्रियते किमर्थं राधो कर्मकात् राधो कर्मात् इति किञ्चित् सूत्रं वर्तते तेन किं विधीयते श्यन् इति विकरणप्रत्ययः राधधातोः अकर्मकादेव विधीयते यदि अकर्मकः न भवति अयं राधधातुः तदा तु श्यन् न भवति इति अवगतमिदम् अतः श्यन् विकरण विधानात् राधो कर्मकात् इति
नियमेन अकर्मकादेव श्यन् भवति इति उक्तत्वात् अत्र राध्यति इति प्रयोगाच्च श्यन् विकरणविधानाच्च अकर्मकः अयं धातुः इति वदति। अन्यथा राधो कर्मकादिति नियमात् श्यन् न स्यात्। अन्यथा नाम यदि अयम् अकर्मकः न स्यात् तदा अस्मात् श्यन् इति विकरणप्रत्ययः न स्यात्। एवं च किं कृष्णस्य शुभम् अशुभं वा इति पृष्टः गर्गः कृष्णविषयकं शुभाशुभं पर्यालोचयति इत्यर्थः। कृष्णाय राध्यति, कृष्णाय ईक्षते, अनयोः वाक्ययोः अर्थः कः इति चेत् कृष्णस्य शुभाशुभं कथं वर्तते इति पृष्टः गर्गः कृष्णविषयकं शुभाशुभं पर्यालोचयति। कृष्णाय राध्यति नाम कृष्णविषयकं शुभाशुभं पर्यालोचयति। कृष्णाय ईक्षते नाम कृष्णविषयकं शुभाशुभं पर्यालोचयति इत्यर्थः भवति। कृष्णस्य संप्रदानत्वं षष्ट्यपवादः। अत्र षष्ठी प्राप्ता, षष्ठीं बाधित्वा संप्रदानसंज्ञा विधीयते। नाम संप्रदानसंज्ञा विधीयते तेन चतुर्थी भवति। षष्ठी तु शेषे अर्थे प्राप्नोति, अतः तस्य अपवादत्वेन संप्रदानसंज्ञा संप्रदाने च चतुर्थी इति कृष्णस्य संप्रदानत्वं षष्ठ्यपवादः इति बोधयति। अवगतं वा इदम्? अत्र संसिद्धौ इत्यस्य कः अर्थः? संसिद्धः नाम संसिद्धः राधसंसिद्धः इत्यस्य निष्पन्नः इति तादृशः अर्थः भवति खलु सः। परन्तु अत्र सः अर्थः न स्वीक्रियते इति वदति। धातोः यद्यपि अर्थः अन्यः वर्तते परन्तु विप्रश्न इति लिङ्गात्, सूत्रे विप्रश्न इति शब्दस्य प्रयोगात् राध इति धातोः अर्थान्तरे एव ग्रहणम् अस्ति इति अतः एव वदति प्रश्नविषय शुभाशुभ पर्यालोचनम् इति। किन्तु ज्ञानार्थं पृच्छामि। संसिद्धि इत्यस्य कः अर्थः? तत्र त्रुटितं जातं। संसिद्धि इत्यस्य अर्थः कः? तदेव उक्तवती खलु, सिद्धः इति यथा संसिद्धः। धन्यवादः। इति एतावता इदमपि सूत्रमत्र समाप्तम्। अन्यत् किमपि अत्र शेखरे अपि किमपि नास्ति। पूर्वसूत्रापवादोऽयम् इदं समाप्तं। राधीक्ष्योः प्रश्नविषयार्थपर्यालोचनमर्थः इति वदति। लघुशब्देन्दुशेखरे अपि राधीक्ष्योः राधधातोः ईक्षधातोश्च प्रश्नविषयार्थपर्यालोचनम् इति एव अर्थः इति वदति। कर्मणः प्रश्नविशेष्य धात्वर्थेन उपसंग्रहात् अकर्मकौ एतौ अत एव श्यन् राधो कर्मकादेव इत्युक्तेः। राधो कर्मकादित्युक्तेः अत्र श्यन् इति विकरणप्रत्ययः कृतः। कृष्णसम्प्रदानकं शुभाशुभपर्यालोचनम्। कृष्णाय राध्यति, कृष्णाय ईक्षते नाम कृष्णसम्प्रदानकं पर्यालोचनम्, शुभाशुभपर्यालोचनम् इति एतस्य अर्थः भवति इति वदति। अनन्तरं प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता। पठामो वा इदम् अथवा एतावदलं वा? प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता। भवतु तर्हि अत्र समापयामः।